नमः स्वागतम्। टिक टिक विन्मय भावना परिणत प्रत्यूष वेला कला लालित्यांचित सत्य सुंदर शिवाकाशस्फुरद्धीधिते श्री विद्या प्रतिपाद्य तत्त्वमहिते श्रीदेवी पद्मालये भिक्षां देहि सवित्रे सर्वजगतां मातर्महालक्ष्मी वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं यन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीम्। नमस्सभायै सर्वेभ्यः स्वागतम्। सान्दीपनि वेदविद्या प्रतिष्ठान इत्यस्याः संस्थायाः सौजन्येन संस्कृतपरिषदा आयोज्यमानायां वेदविज्ञानशतव्याख्यानसममालिकायाम् अद्य पञ्चषष्टितमं व्याख्यानकुसुमं वर्तते। अद्यतन व्याख्यातारः सन्ति श्रीमान् जोशी भरद्वाजः। अद्यतन विषयः वर्तते तावत्पर्यन्तं तत्र वेदवेदाङ्गानि संहिता ब्राह्मण इत्यादि ग्रन्थ विषयान् अधिकृत्य व्याख्यानानि आसन्। अद्य नाम अस्माकं दर्शनं द्विविधं दृश्यते, आस्तिकदर्शनं नास्तिकदर्शनमिति। तत्र नास्तिकदर्शनेषु चार्वाकदर्शनम् अन्यतमं वर्तते। चार्वाकदर्शनम् अधिकृत्य अद्य व्याख्यानं भविष्यति। अद्यतन व्याख्यातुः जोशी भरद्वाजाय अहं संस्कृतपरिषत् पक्षतः स्वागतं व्याहरामि। एवमेव अद्यतन सभायाः अध्यक्षाः वर्तन्ते अस्माकं निदेशकवर्याः आचार्य के नीलकण्ठमहोदयाः, तेभ्यः अपि स्वागतं व्याहरामि। एवमेव अद्यतन सभायाम् उपस्थितेभ्यः सर्वेभ्यः संस्कृत विद्वद्भ्यः विदुषीमणिभ्यः अहं हार्दिकं स्वागतं व्याहरामि। व्याख्यानात् पूर्वम् आचार्यवर्यान् के नीलकण्ठमहोदयान् अध्यक्षीय भाषणेन अस्मान् उद्बोधयन्तु इति प्रार्थये। हरिः ओम् श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। वेदव्याख्यानमालिकायाम् अद्य पञ्चषष्टितमं व्याख्यानम् अस्ति। अद्य अस्मान् उद्दिश्य अस्मान् सर्वान् अपि चार्वाकदर्शनम् ईक्षणम् इति चार्वाकदर्शनस्य परिचयं कर्तुम् अत्र सिद्धः वर्तते युवा विपश्चित् जोशी भरद्वाजः। जोशी भरद्वाजं भवन्तः सर्वे जानन्ति। अस्माकम् अत्यन्तं प्रियतमः शिष्यः। प्रायः 12 वर्षाणि यावत् द्वैतसिद्धान्तम् अधीतवान् अयं। मन्त्रालये साक्षात् राघवेन्द्रस्वामिनां सकाशे। न केवलं द्वैतवेदान्तम्, अस्य तु संशोधनं निरन्तरं प्रचलति। यद्यपि द्वैतवेदान्तम् अधीतवान् तथापि अद्वैतवेदान्ते, विशिष्टाद्वैतवेदान्ते एवञ्च दर्शनेषु षट्स्वपि अस्य चिन्तनं सर्वथा प्रचलति इति अहं सगर्वं वदामि। एवम् एतादृशाः युवानः विपश्चितः इदानीन्तनकाले अत्यन्तं विरलतया दृश्यन्ते। संस्कृतकादम्याः सौभाग्येन एतादृशः युवा विपश्चित् अत्र अस्माभिः सह कार्यं कुर्वन् अस्ति इति अहम् अत्यन्तम् आनन्दम् अनुभवामि।
चार्वाकदर्शनस्य परिचयं करोतु इति अहं तम् उक्तवान्। यद्यपि वयं सर्वेपि प्रायः किमर्थमिति चेत् MA संस्कृतम् अधीत्य वयम् आगताः अत्र, तस्मात् कारणात् MA कक्षायां तु दर्शनानां परिचयः वर्तते इति कृत्वा, यद्यपि दर्शनशास्त्रम् अस्माभिः यथा भरद्वाजः शास्त्राणि अधीतवान् तथा अस्माभिः दर्शनशास्त्रं यद्यपि नाधीतं तथापि किञ्चित् परीक्षासु उत्तीर्णतां प्राप्तुं किञ्चित् परिचयम् अस्माभिः सर्वैः अपि प्राप्तं वर्तते इत्यत्र न सन्देहः। चारुः आपातमनोरमः लोकचित्तापकर्षकः इति यावत् वाकः वाक्यम् अस्य इति चारुवाकशब्दस्य व्युत्पत्तिः वयं श्रुतवन्तः। एवञ्च चारु लोकसम्मतो वाको वाक्यं यस्य इत्यपि व्युत्पत्तिः दृष्टमस्माभिः। तत्र सर्वदर्शनसंग्रहे अस्माभिः पठितम् अस्ति यत् अथ कथं परमेश्वरस्य निःश्रेयसपदत्वम् अभिधीयते बृहस्पतिमतानुसारिणा नास्तिकशिरोमणिना चारुवाकेण दूरोत्सारितत्वात् दुरुच्छेदं हि चारुवाकस्य चेष्टितम् प्रायेण सर्वप्राणिनस्तावत् किं वदन्ति यावज्जीवं सुखं जीवेत् नास्ति मृत्योरगोचरः भस्मीभूतस्य देहस्य पुनरागमनं कुतः। एवं केवलं चार्वाकदर्शनस्य परिचयम् अस्माभिः किञ्चित् अधीतं वर्तते दर्शनान्युद्दिश्य। एवं यथा मया आदौ उक्तम्, अत्र अस्ति अस्माकं युवा विपश्चित् भरद्वाजः, जोशी भरद्वाजः। शुभाशीर्भिः सह तम् अत्र आह्वयामि अस्मान् चार्वाकदर्शनस्य विषये बोधयितुं। भरद्वाज आगच्छतु। महोदय, रूपेण मां कर्तुं शक्नोमि? किञ्चित् उच्चैस्वरेण वदतु भरद्वाज। आम्, न श्रूयते। अधुना श्रूयते महोदय? नो, लो वाइस। महोदय, सन्तोष महोदय मां को-होस्ट् कर्तुं शक्नुवन्ति वा? किञ्चित् शेर् कर्तुम् इच्छामि। उत्तमं, कृतवान्। श्रीगुरुभ्यो नमः। हरिः ओम्। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय बुद्धाय च नमो नमः। अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहम्। मुकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रं तमाश्रये। श्रीगुरुभ्यो नमः। अत्र उपस्थितवद्भ्यः गुरुभ्यः आचार्य अध्यक्षेभ्यः आचार्यके नीलकण्ठ महाभागेभ्यः तथा महर्षि सांदीपिनी राष्ट्रीय वेद विद्या प्रतिष्ठान सदस्येभ्यः पुनश्च अधिकारिभ्यः संतोष महोदयेभ्यः आदौ नमः कुसुमाञ्जलिं समर्पयामि। तथा अत्र मातृतुल्या वर्तते रमादेवी महोदय, ताभ्यः अहं पुनरेकवारं नमस्कारं समर्प्य मम विषयम् अहं यथामति प्रस्तोतुम् इच्छामि। भरद्वाज, इतोपि किञ्चित् स्पष्टं कर्तुं शक्नोषि? ध्वनिः न्यूनः वर्तते, स्वरः न्यूनः वर्तते। आम्, इतोपि किञ्चित् अधिकम् उच्चैः वदामि। उच्चैः। यस्, इदानीं सम्यक्। मम विषयस्तावत् वर्तते चारुवाक दर्शन ईक्षण अथवा चारुवाक मत ईक्षणम् इति। आदौ चारुवाक दर्शनं तावत् दर्शनेषु अन्यतमं वर्तते। अतः दर्शनशब्दस्य व्युत्पत्तिं यदा पश्यामः, दृशधातोः
भावार्थे करणार्थे ल्युट् प्रत्यये कृते सति दर्शनशब्दस्य निष्पत्तिः भवति। एवञ्च दर्शनं नाम येन परमं तत्त्वं ज्ञायते अर्थात् परमं तत्त्वम् अवबुध्यते तदेव दर्शनम् इत्युच्यते। अनन्तरं दर्शनानि कथम् आगतानि पुनः दर्शनानां प्रादुर्भावः कथं सञ्जातम् इति विषये अहं यत्किञ्चित् वक्तुकामोऽस्मि। प्रायः सर्वे जानन्ति वेदाः सर्वप्राचीनाः इति। पुनः तत्र वेदानाम् अर्थावगमनाय संरक्षणाय वेदाङ्गानि निर्मितानि। तदनन्तरं वेदवाङ्मयान्तर्गतत्वेन ब्राह्मणाः आरण्यकाः उपनिषदः समागताः। तदनन्तरं सूत्रसाहित्यं स्मृतिसाहित्यं च आरचितम्। तत्र सूत्रसाहित्यप्रपञ्चे एव सर्वाणि दर्शनानि उत्पन्नानि। कुतः एतानि दर्शनानि आगतानि तेषाम् आवश्यकता किम् इति चेत् लोके सर्वेपि मानवः सुखम् इच्छन्ति दुःखम् एकेपि न इच्छन्ति दुःखनिवृत्तिम् इच्छन्ति। तदर्थं लौकिक उपायाः बहवः सन्ति परन्तु तैः उपायैः केवलं नाम तात्कालिकसुखमेव भवति न तु शाश्वतसुखम्। अतः शाश्वतसुखप्राप्त्यर्थं तत्र पुरुषार्थाः सन्ति धर्म अर्थ काम मोक्ष इति। तत्र धर्मार्थकामाः ये वर्तन्ते ते सर्वेपि अनित्याः इति एवं श्रूयते। तद्यथा इह कर्मचितः लोकः क्षीयत एवमेव अमुत्र पुण्यचितः लोकः क्षीयते इति। अनेन किं ज्ञायते धर्मार्थकामाः अनित्याः। पुनः यः मोक्षः वर्तते सः नित्यः। नाम मोक्षगमनात् परं पुनः प्रत्यागमनं न विद्यते। केवलं मोक्षे सः सुखेन तिष्ठति इति श्रुत्या प्रतिपादितं। न सः पुनरावर्तते इत्यादि श्रुत्यादिभिः मोक्षस्य नित्यत्वं प्रतिपादितम्। एवञ्च चतुर्विध परमपुरुषार्थेषु अन्यतमेषु यः मोक्षः विद्यते तस्य मोक्षप्राप्त्यर्थं मार्गनिरूपणरूपेण वर्तन्ते एतानि दर्शनानि। तदर्थमेव एतानि दर्शनानि आगतानि। अनन्तरं तर्हि दर्शनेषु कति भेदाः सन्ति कथं विभक्तं दर्शनम् इति विषये यत्किञ्चित् वदामि। तत्र दर्शनवाङ्मयं तावत् द्विधा विभक्तम् आस्तिकदर्शनं नास्तिकदर्शनं चेति इति विदितः विषयः। तत्र आस्तिकं नाम यस्य पारलौकिकविषयप्रवृत्तिः इत्युक्ते परलोकस्य परलोके विद्यमानः यः विषयः वर्तते तत्र ये प्रवृत्तिं कुर्वन्ति ते आस्तिकाः। पारलौकिकविषये ये प्रवृत्तिं न कुर्वन्ति ते नास्तिकाः। तत्प्रतिपादिकं दर्शनं आस्तिकदर्शनं। पारलौकिकविषये प्रवृत्तिं मा कुर्वन्तु इति यत् दर्शनं प्रतिपादयति तद् नास्तिकदर्शनम्। आस्तिकनास्तिकशब्दौ तु अस्ति नास्ति दिष्टं मतिः इति पाणिनिसूत्राधारेण ठक् प्रत्यये कृते सति आस्तिकनास्तिकशब्दयोः निष्पत्तिः सञ्जातः। अर्थात् वेदप्रामाण्यं ये अङ्गीकुर्वन्ति ते आस्तिकाः भवन्ति। वेदस्य प्रामाण्यं ये नाङ्गीकुर्वन्ति ते नास्तिकाः। अर्थात् वेदप्रामाण्यम् अङ्गीकृत्य यत् दर्शनम् आगतं तत् आस्तिकदर्शनं। वेदस्य प्रामाण्यम् अनङ्गीकृत्य यत् दर्शनम् आगतं तत् नास्तिकदर्शनम् इति आहत्य अस्य शब्दस्य अभिप्रायः। कथम् आस्तिक नास्तिक दर्शनानि कथम् आगतानि इति विषये एकं चित्रं वर्तते। अत्र दर्शनम् इतः पूर्वं मया उक्तम् आस्तिकं नास्तिकम् इति। तदेव वैदिकम् अवैदिकम् इति। तत्र वैदिकदर्शने तर्कः तन्त्रः साङ्ख्यम् इति भेदः। तत्र तर्के वैशेषिकदर्शनं भिन्नं वर्तते
न्यायदर्शनं भिन्नं वर्तते। तन्त्रे शब्दः अर्थः इति। शब्दः इत्युक्ते व्याकरणमिति जानन्ति। अनन्तरम् अर्थे तावत् पूर्वमीमांसादर्शनम् उत्तरमीमांसादर्शनं। नाम पूर्वमीमांसादर्शनम् इत्युक्ते जैमिनिना प्रणीतदर्शनं, तदेव कर्मकाण्डनाम्ना उच्यते। अनन्तरम् उत्तरमीमांसादर्शनम् इत्युक्ते वेदान्तः, तदेव ज्ञानकाण्डेन लोके प्रचक्ष्यते। तस्य कर्ता वेदव्यासमहर्षिः। पूर्वमीमांसायामपि प्रभाकरस्य अन्यत् मतं वर्तते, भट्टस्य अन्यत् मतं वर्तते, अनन्तरं मुरारिमिश्रस्य अन्यत् मतं वर्तते। अनन्तरम् उत्तरमीमांसा विषये तावत् तत्र अद्वैतः, द्वैतः, शुद्धाद्वैतः, द्वैताद्वैतः, विशिष्टाद्वैतः, अचिन्त्यभेदाभेदः इति एतानि मतानि आगतानि। तत्र शुद्धाद्वैतेपि निम्बार्कस्य मतं भिन्नं वर्तते, वल्लभाचार्यस्य मतं भिन्नं वर्तते, रामानन्दस्यापि मतं भिन्नं वर्तते। विशिष्टाद्वैतेपि चिदचित् विशिष्ट अद्वैतं भिन्नं वर्तते, शक्तिविशिष्ट शिवाद्वैतमपि भिन्नं वर्तते इति एतानि सर्वाणि दर्शनान्यपि आस्तिकदर्शनेषु अन्तर्भवन्ति। अनन्तरं नास्तिकदर्शनं, तदेव अवैदिकशब्देन उच्यते। तत्र सर्वप्रथमं वर्तते चारुवाकदर्शनं, जैनदर्शनं, बौद्धदर्शनम् इति। तत्र चार्वाकदर्शने देहात्मवादिनः भिन्नाः, इन्द्रियात्मवादिनः भिन्नाः वर्तन्ते। अनन्तरं जैनदर्शने तावत् श्वेतम्बरः, दिगम्बरः। श्वेताम्बरेपि मूर्तिपूजकाः, स्थानकवासिनः, ठेरापन्थिनः। अनन्तरं बौद्धमते हीनयानः, महायानः इति भेदः। हीनयानेपि वैभाषिकाः भिन्नाः, सौत्रान्तिकाः भिन्नाः, महायानेपि योगाचाराः भिन्नाः, माध्यमिकाः भिन्नाः इति एवं रूपेण अस्माकं दर्शनेषु एतादृशचित्रं दृश्यते। प्रकृतं मम विषयः वर्तते चारुवाकदर्शनम्। अतः प्रथमं चारुवाकदर्शनस्य, चारुवाकशब्दस्य कः अर्थः इत्यादि विषयान् सर्वं ज्ञात्वा अनन्तरं सिद्धान्ते प्रविशामः। प्रथमं तावत् सर्वेषु नास्तिकदर्शनेषु प्रथमं स्थानं वर्तते चार्वाकदर्शनस्य। अत्र चार्वाकशब्दस्य व्युत्पत्तिः एवं वर्तते। इतः पूर्वं नीलकण्ठमहोदयैः प्रतिपादितं। तत् भिन्नं किञ्चित् मया तस्य सारांशरूपेण यत्किञ्चित् अहं वदामि। चार्वी इत्युक्ते श्रवणमात्रेण मनोहारिणी वाक् इत्युक्ते वचनं। ఎవరి మాటలైతే వినడానికి చాలా ఆనందాన్ని ఆనందాన్ని పుట్టిస్తాయో అటువంటి మాటలని చారువాక మాటలు అని అంటారు. నామ శ్రవణ మాత్రేణ మనః యత్ ఆహ్లాదం జనయతి యత్ వచనం तादृश वचनस्य यः कर्ता भवति सः चारुवाकः इति अस्य शब्दस्य अभिप्रायः। अस्यैव दर्शनस्य लोकायतदर्शनं, लोकायतिकदर्शनं, पाषाण्डदर्शनं, बाह्यदर्शनं, देहात्मवादः इत्यादीनि बहूनि नामान्तराणि विद्यन्ते अस्य दर्शनस्य। पुनः अस्यैव शब्दस्य षड्दर्शनस्य टीकाकारः गुणरत्नः एवं वदति। चर्व अदनीत्यस्मात् धातोः निष्पन्नः अयं शब्दः। चर्वन्ति इत्युक्ते भक्षयन्ति, किं तत्त्वतः न मन्यन्ते, केवलं तत्र यदस्ति तदेव स्वीकुर्वन्ति। तत्र यद् तत्त्वमस्ति इति अज्ञात्वा ते यत् कार्यं कुर्वन्ति ते एव चार्वाकाः इति तस्य अभिप्रायः। अनन्तरं भारतीयदर्शनग्रन्थे उमामिश्रमहोदयः अपि एवं कथयति। मानवजीवनस्य विकासमार्गः निम्नस्तमस्तरः वर्तते। यत्र अस्माकं बुद्धिः स्थूला भवति, तया बुद्ध्या स्थूलवस्तूनां ज्ञानमेव जायते। तत्र स्थित्वा सा बुद्धिः आत्मनः अन्वेषणं करोति, उपोपलब्धये उत्कण्ठिता अस्ति। अस्यां स्थितो यदपि ज्ञानं लभ्यते, यदपि दिग्दर्शनं भवति, तदेव चार्वाकदर्शनम् इति सः भारतीयदर्शनग्रन्थे सः अवादीत्। अनन्तरं तत्रैव अन्यत् पदं वर्तते लोकायत। तस्यापि गुणरत्नः एवं वदति। लोकाः इत्युक्ते निर्विचाराः सामान्याः लोकाः।
आयतम् इत्युक्ते तद्वद् आचरन्ति स्म इति लोकायताः, तदेव लोकायतिकाः इति तस्य व्युत्पत्तिं दर्शयति। एवमेव वाल्मीकिरामायणेपि लोकायतशब्दः श्रूयते। कचिन्नलोकायतिकान् ब्राह्मणान् तात सेवसे अनर्थकुशलाः ह्येते बालाः पण्डितमानिनः धर्मशास्त्रेषु मुख्येषु विद्यमानेषु दुर्बुधाः बुद्धिम् अन्वीक्षिकीं प्राप्य निरर्थं प्रवदन्ति ते इति तत्रापि अस्माकं वाल्मीकिरामायणेपि लोकायति इति शब्दस्य श्रवणं भवति। अनन्तरम् अस्य प्रणेता कः, चार्वाकदर्शनस्य प्रणेता कः इति चेत् तस्मिन् विषये किञ्चित् अहं सङ्कलितवान्, तद् किञ्चित् अहं प्रस्तौमि। चार्वाकस्य मतधारा तु सर्वप्राचीना वर्तते इति सर्वैः पण्डितैः अङ्गीकृतः विषयः। तत्र ऋग्वेदेपि अस्य मतस्य सूचना भवति। पुनश्च बृहदारण्यकोपनिषदि अपि याज्ञवल्क्यः मैत्रेयीं प्रति चार्वाकदर्शनम् उपदिशति। एतेभ्यो भूतेभ्यो समुत्थाय तान्येव अनुविश्यति न प्रेत्य सन्न्यास्ति इति। नाम चत्वारः भूताः वर्तन्ते, तेभ्यः एव चैतन्यम् उत्पद्यते, मरणमेव मुक्तिः इत्येवं रूपेण याज्ञवल्क्यः अपि तत्र मैत्रेयीं प्रति सः उपदिशति। अतः बृहदारण्यकोपनिषदि अपि अस्माकं चार्वाकदर्शनम् उपलभ्यते। पुनः श्वेताश्वतरोपनिषदि अपि सृष्टेः उत्पत्तिप्रसङ्गे तत्र कानिचन मतानि उपलभ्यन्ते। कालवादः, स्वभाववादः, नियतवादः, यदृच्छवादः, भौतिवादः इति। किञ्च प्रायः तानि सर्वाणि ते सर्वेपि वादाः चार्वाकसम्बद्धवादाः एव भवन्ति। अनन्तरं महाभारतेपि देहात्मवादः अपि दृश्यते। एवं रामायणे, मनुस्मृतौ, पुराणेषु प्रायः सर्वेषु शास्त्रेषु, सर्वेषु दर्शनेषु अपि अस्य मतस्य छाया दृश्यते, केवलं छाया मात्रं दृश्यते। अस्तु, तर्हि तस्य प्रणेता कः, कः कं प्रति आदौ उपदिदेश इति चेत् प्रबोधचन्द्रोदय नाटके एका कथा अस्माकं श्रूयते। तत्र यदा दानवाः यज्ञयागादिकं कृत्वा देवताभ्यः अपि अधिकं बलं प्राप्तवन्तः, तदा सर्वाः देवताः अपि बृहस्पतिं प्रार्थितवन्तः। तदा बृहस्पतिः, देवगुरुः बृहस्पतिः शुक्राचार्यस्य अनुपस्थितौ दानवेभ्यः एतत् मतम् उपदेशं कृतवान् इति एका कथा दृश्यते। अत एव अस्य शास्त्रस्य बार्हस्पत्यदर्शनम् इत्यपि नामान्तरं विद्यते। अत्र वेदे अपि बृहस्पतिनाम्ना बहवः भवन्ति। ऋग्वेदे द्वयोः बृहस्पत्योः नाम श्रूयते, एकः अङ्गिरसः इति, अन्यः लौक्यः इति। एवञ्च अत्र एवम् अनुमेतुं शक्यते, लौक्यबृहस्पतिरेव अस्य मतस्य प्रचारकः इति एवम् ऊहितुं शक्यते। एवञ्च यदा बृहस्पतिः दानवेभ्यः उपदिदेश, तदा दानवेषु अन्यतमः वर्तते चार्वाकः। स एव चार्वाकः बृहस्पतिना यत् उक्तं तस्यैव अधिकं प्रचारं कृतवान्। अत एव चार्वाकदर्शनम् इति तस्य प्रसिद्धिं प्राप्तं, तस्य दर्शनस्य प्रसिद्धिः अभवत्। अतः अत्र प्रबोधचन्द्रोदय नाटके एवं वाक्यं दृश्यते, वाचस्पतिना प्रणीय चार्वाकाय समर्पितं तेन च शिष्योपशिष्यद्वारेण बहुलीकृतं तन्त्रम्। पुनश्च हरिवंशेऽपि अन्या कथा श्रूयते। किमिति चेत् यदा दानवेभ्यः अपि देवताभ्यः अपि दानवाः अधिकं बलं प्राप्तवन्तः, तदा सर्वाः देवताः रजि इति कश्चन महाराजः वर्तते, तं प्रति गत्वा प्रार्थितवन्तः युद्धे कथमपि जयः भवेत् इति। तदा सः रजिमहाराजः एवं वदति, यदि युद्धे जयं प्राप्नुवः वयम् अवश्यं तत्र
इन्द्रपदवीं मह्यं दातव्यम् इति। सः धर्मनिष्ठः अस्ति इति अङ्गीकृत्य सर्वाः अपि देवताः तं जयानन्तरं तं इन्द्रपदवीं तत्र इन्द्रपदव्यां तम् उपवेशितवन्तः। किञ्चित् कालानन्तरं सः मृतः। अनन्तरं रजिमहाराजस्य ये पुत्राः सन्ति तस्य अनन्तरम् अहमेव इन्द्रपदवीम् आरोहामि इति सर्वे तत्र आगताः। तदा सर्वाः देवताः बृहस्पतिं प्रार्थितवन्तः। तदा बृहस्पतिः इदं मतं तत्र उपदेशं कृतवान्। धर्माधर्मादयः एव न सन्ति, वेदाः सर्वेपि अप्रामाणिकाः, एवम् उपदेशकरणेन तेषां मतिः भ्रमः, ते भ्रान्ताः अभूवन्। तदा झटित्येव अधःपातं पतितवन्तः इति अन्या कथा अपि एवं रूपेण चार्वाकदर्शनम् अधो भूलोके आगतम् इति अन्य हरिवंशपुराणे अपि एषा कथा श्रूयते। अस्तु, तर्हि चार्वाकः कः, तस्य विषये यत्किमपि लभ्यते वा इति चेत् प्रायः सः कुत्रापि बृहस्पतिप्रणीतानां सूत्राणां स एव व्याख्यानं सर्वत्र कृत्वा प्रसारितवान्, किन्तु लिखितरूपेण कुत्रापि नोपलभ्यते। परन्तु चार्वाकस्य विषयस्तावत् महाभारतस्य शान्तिपर्वणि एका कथा श्रूयते। नाम दुर्योधनस्य मित्रेषु अन्यतमः वर्तते कश्चन चार्वाकः इति। सः यदा युधिष्ठिरं निन्दनं कृतवान् तदा युधिष्ठिरस्य कोपबलेन सः विदग्धः अभवत् इति एवं रूपेण तस्य क्वचित् विषयः तत्र उपलभ्यते। एवं काशिकावृत्तौ अपि केवलं तस्य नाम श्रूयते। तावदेव चार्वाकस्य परिचयः अस्माकं पुराणेषु उपलभ्यते। अनन्तरं चार्वाकग्रन्थाः, तत्र चार्वाकमुद्दिश्य मन्त्राः वा भवतु, सूत्राणि, श्लोकाः, कारिकाः, व्याख्यानानि, टीकाः, प्रबन्धाः अधिकाधिकतया कुत्रापि नोपलभ्यन्ते। तत्सम्बद्धरचितग्रन्थेषु अल्पसङ्ख्याकाः विषयाः एव उपलभ्यन्ते, परन्तु व्याकरणे, रामायणे, महाभारते एव किञ्चित् अधिकं दृश्यते। एवञ्च तत्र रामायणे तावत् यदा रामः पितृवाक्यपरिपालनेन अयोध्यां त्यक्त्वा वनं प्राविशत्, तदा रामं प्रति भरतेन सह जाबालिमहर्षिः अपि तत्र आगत्य रामं प्रति उपदेशं करोति, भवान् आगच्छतु, तत्र यदि दशरथः भवति चेदेव तस्य वाक्यपरिपालनं कर्तव्यम्। अधुना दशरथः एव नास्ति, कुतः तस्य परिपालनं, वाक्यस्य परिपालनं कर्तव्यं? पुनः मृतस्य श्राद्धादिकमेव मास्तु इत्यादि रूपेण तत्र बृहद् रूपेण तत्र वाल्मीकिरामायणे श्रूयते चार्वाकदर्शनम्। आश्वासयन्त भरतं जाबालिः ब्राह्मणोत्तमः उवाच रामं धर्मज्ञं धर्मोपेतमिदं वचः अष्टका पितृदेवत्याम् अत्ययं प्रसुतो जनः अन्नस्योपद्रवं पश्य मृतो हि किमशिष्यसि इत्यादि रूपेण तत्र वाल्मीकिरामायणे अस्माकं चार्वाकसिद्धान्तस्य विषयाः उपलभ्यन्ते। महाभारतेपि ते सर्वेपि विषयाः क्वचित् रूपेण उपलभ्यन्ते। अस्तु, अनन्तरं चार्वाकस्य सिद्धान्तः कः? तत्र चार्वाकेन यत् तत्त्वम् अङ्गीकृतम् इति चेत् चतुर्विधपुरुषार्थेषु केवलं चार्वाकः अर्थकामौ एव सः मन्यते। एवञ्च अर्थकामो एव पुरुषार्थो मन्यमानः चार्वाकः एवं वदति, यावज्जीवं सुखं जीवेत् नास्ति मृत्योरगोचरः भस्मीभूतस्य देहस्य पुनरागमनं कुतः इति। तस्यैव पाठान्तरमपि विद्यते, यावज्जीवं सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् भस्मीभूतस्य देहस्य पुनरागमनं कुतः इत्यपि। एवञ्च अस्य अभिप्रायः कः इत्युक्ते, सर्वेपि मानवाः अवश्यं यदा कदापि मरणं प्राप्नुवन्ति। देह एव आत्मा इत्यतः यदा कदापि शरीरं भस्मीभवति, पुनः नष्टस्य शरीरस्य आगमनं कदापि न विद्यते। अतः यावत्पर्यन्तं वयं जीवेम तावत्पर्यन्तं सुखेन जीवितुं प्रयत्नं कुर्मः इति तस्य श्लोकस्य अभिप्रायः इति तस्य प्रधानं तत्त्वं वर्तते। अनन्तरं सः केवलं 4 एव तत्त्वानि अङ्गीकरोति। तत्र
पृथिवी अप तेजः वायुः इति। नाम ते एव चत्वारि भूताः एव देहरूपेण परिणमन्ति। अनन्तरं ते एव तेभ्यः एव तत्र चैतन्यम् उपजायते। तत्र उदाहरणं तावत् सर्वदर्शनसङ्ग्रहे दृश्यते किन्वादिवत् किन्वादिभ्यः समेतेभ्यो द्रव्येभ्यो मदशक्तिवत् इति। नाम यथा किन्वमिति यत् द्रव्यं वर्तते तत् वस्तुतः तस्मिन् मादकताशक्तिः नास्ति, तथापि इतरपदार्थसंयोजनेन तत्र यथा मादकशक्तिः जायते तथैव वस्तुतः भूतेषु चतुर्षु भूतेषु चैतन्यशक्तिः नास्ति, तथापि इतरपदार्थसंयोजनेन नाम भूतानां संयोजनेन तत्र चैतन्यशक्तिः उत्पद्यते इति। अस्तु, तथा इतोपि लौकिक उदाहरणं वयं स्वीकुर्मश्चेत् तत्र ताम्बूलं वयं पश्यामः, तमलपाकु इति। तत्र तत् ग्रीन् कलर् मध्ये भवति, तत्र सुन्नमिति तत् वैट् कलर् मध्ये भवति, परन्तु द्वयोः मिश्रणेन तत्र यथा रक्तवर्णम् उत्पद्यते तथैव अत्रापि भूतानां संयोजनेन तत्र चैतन्यम् उत्पद्यते इति तस्य अभिप्रायः। एवञ्च अत्र चत्वारि भूतानि भूमिवार्यनिलानिलाः चतुर्भ्यः खलु भूतेभ्यः चैतन्यम् उपजायते किन्वादिभ्यः समेतेभ्यो द्रव्येभ्यो मदशक्तिवत् इति। तत्र चत्वारि भूतेभ्यः एव चैतन्यं जायते इति तस्य अभिप्रायः। तर्हि अत्र अस्माकं सन्देहः भवति, किमुक्तवान्? देह एव आत्मा, देहातिरिक्तं कश्चन आत्मा एव नास्ति इति सः प्रतिपादितवान्। परन्तु अस्माकं लोके व्यवहाराः भवन्ति किल, स्थूलः अहम्, अहं कृशः अहं, कृष्णवर्णोऽहं, श्वेतवर्णोऽहं, रक्तवर्णोऽहम् इत्यादि व्यवहाराः तु अस्माकं लोके उपलभ्यन्ते। तर्हि तेषां व्यवहाराणां का गतिः इति चेत् सः तस्मिन् विषये सम्यक् उत्तरं वदति। यथा शीतलं जलम् उष्णं जलम् इत्यादि व्यवहाराः वर्तन्ते, तत्र शीतलजलयोः शीतलमेव जलं भवति, उष्णमेव जलं भवति। एवञ्च शीतलजल उष्णजलयोः यथा समानाधिकरण्यस्य विद्यमानत्वात् तयोः यथा अभेदः वर्तते, तथैव स्थूलः अहं कृशः अहम् इत्यत्रापि स्थूलः इत्युक्ते शरीरम्, अहम् इत्युक्ते आत्मा, तयोः अपि समानाधिकरण्यविद्यमानत्वात् देह एव आत्मा भवति। तत्र प्रत्युदाहरणमपि दर्शयति। देवदत्तस्य गृहम् इत्यत्र देवदत्तस्य इति षष्ठीप्रयोगः वर्तते, गृहम् इति। नाम अत्र देवदत्तसम्बद्धम् इदं गृहम् इति कथनेन देवदत्तः भिन्नः गृहं भिन्नम् इति तत्र यथा भेदः दृश्यते, वैयधिकरण्यविद्यमानत्वात् तत्र यथा भेदः दृश्यते तथा शीतलजलयोः तादृशभेदः नास्ति इत्यतः समानाधिकरण्यस्यैव विद्यमानत्वात् तत्र शीतलं जलम् उष्णं जलम् इत्यादि व्यवहारः तत्र अभेदव्यवहारः एव। तथैव स्थूलोऽहं कृशोऽहम् इत्यत्रापि अभेदव्यवहारः एव इति सः कथयति। तर्हि लोके अस्माकं अन्यः अपि व्यवहारः विद्यते, मम शरीरम् इति। नाम मम शरीरं, मम इति षष्ठी विभक्तिः वर्तते, अतः तत्रापि वैयधिकरण्यविद्यमानत्वात् कथं तत्र अभेदः इति चेत् तत्रापि एकां कथां सः बोधयति। राहोः शिरः इति वयं प्रयोगं कुर्मः। वस्तुतः यदा अमृतमथनानन्तरं दानवेषु कश्चन दानवः तत्र अमृत देवतानां पङ्क्तौ यदा उपविष्टः तदा तद् दृष्ट्वा विष्णुः चक्रेण शिरः खण्डितम्। अनन्तरं यत् शिरः वर्तते तत् राहुः इति, यत् शरीरं वर्तते तत् केतुः इति नाम्ना लोके प्रसिद्धः अभवत्। एवञ्च इदं राहोः शिरः इति प्रयोगः वर्तते। नाम शिरः एव राहुः, पर तथापि राहोः शिरः इति प्रयोगः भवति। स च प्रयोगः यथा औपचारिकः प्रयोगः तथैव मम शरीरम् इदं मम शरीरम् इति प्रयोगः अपि औपचारिकप्रयोगः इति वदति। अहं स्थूलः कृशोऽस्मि इति
सामानाधिकरण्यतः देहे स्थौल्यादियोगाच्च स एवात्मा न चापरः मम देहोऽयमित्युक्तिः सम्भवात् औपचारिकी इति सः कथयति। अस्य श्लोकस्य अयम् अभिप्रायः। अनन्तरं पुनः पुनः प्रश्नः उदेति। किमिति चेत् लोके प्रमाणानि तावत् केचन तत्र दर्शनेषु अष्टविधप्रमाणानि अस्माकं दृश्यते। प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः, अर्थापत्तिः, अनुपलब्धिः, सम्भवः, ऐतिह्यं। नाम प्रत्यक्षं तु चार्वाकः बौद्धः, अनुमानं तु वैशेषिकः, प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति नैयायिकः, प्रत्यक्षम्, अनुमानं, शब्दः इति वेदान्तिनः, प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः, अर्थापत्तिः इति प्राभाकरः अङ्गीकरोति। प्रत्यक्षम्, प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः, अर्थापत्तिः, अनुपलब्धिः इत्युक्ते अभावः इति भट्टः। पुनः सम्भव ऐतिह्यमिति पौराणिकाः। ते सर्वेपि एवं रूपेण प्रमाणत्वेन अङ्गीकुर्वन्ति। परन्तु चार्वाकस्तु प्रत्यक्षस्यैव प्रामाण्यम् अङ्गीकरोति। तच्च प्रत्यक्षं पञ्चविधं वर्तते। एकं श्रवणेन्द्रियप्रत्यक्षम्, अन्यत् घ्राणेन्द्रियप्रत्यक्षं, स्पर्शेन्द्रियप्रत्यक्षं, रसनेन्द्रियप्रत्यक्षं, चक्षुरेन्द्रियप्रत्यक्षं। केवलं पञ्चविधप्रत्यक्षं तदेव प्रमाणम्, अन्यत् सर्वम् अप्रमाणम् इति सः कथयति। अन्यत् तत्त्वं तस्य। तर्हि अत्र अस्माकम् अन्यः प्रश्नः उदेति। लोके धूमदर्शनेन कुत्रापि वा केवल धूमदर्शनेन अस्माकं तत्र अग्निः तत्र वर्तते इति, अग्निदर्शनं विनैव तत्र अस्माकम् अग्निः विद्यते इति तत्र प्रमाणयितुं शक्नुमः वयम्। तर्हि तत् कथं प्रमाणम् इति चेत् सः अस्मिन् विषये अनुमानस्यैव अप्रामाण्यं वदन् स्वमतं स्थापयति। कथमित्युक्ते, अस्तु अनुमानं किल, तर्हि अनुमानमित्युक्ते किम्? यदा अनुमितिः जायते, लिङ्गपरामर्शः अनुमानमित्युच्यते। लिङ्गपरामर्शो नाम अनुमितिः। पर्वतः वह्निमान् धूमात् इति अनुमानप्रयोगः। तत्र अनुमितिः जायते, पर्वतः वह्निमान्, अनेन अनुमानेन अस्माकं पर्वतः वह्निमान् इति अनुमितिः जायते। तत्र अनुमितिज्ञानार्थं पक्षधर्मता अपेक्षते। पक्षधर्मता इत्युक्ते वह्निव्याप्य धूमवान् अयं पर्वतः इति तत्र पक्षधर्मता। तर्हि पक्षधर्मता ज्ञानार्थं तत्र पक्षधर्मता ज्ञाने व्याप्तिज्ञानम् अन्तर्भूतम्। व्याप्तिः नाम यत्र धूमः तत्र अग्निः इति व्याप्तिः। एवञ्च यत्र धूमः तत्र अग्निः इति व्याप्तिज्ञानं प्रथमं भवेत्। व्याप्तिज्ञानानन्तरं वह्निव्याप्य धूमवानयं पर्वतः इति पक्षधर्मता ज्ञानं भवेत्। पक्षधर्मता ज्ञानेन पर्वतः वह्निमान् इति अनुमितिः जायते। एवञ्च अनुमितिज्ञानार्थम् अस्माकम् अवश्यं व्याप्तिज्ञानम् अपेक्षते। व्याप्तिज्ञानम् अपेक्षते यथा नाम अनुमितेः व्याप्तिज्ञानम् कारणं प्रत्यक्षे तावत् चक्षुरिन्द्रियज्ञानं विनैव अस्माकं वस्तुज्ञानं भवति। तथा व्याप्तिज्ञानं विनैव अनुमितिज्ञानं न जायते। अतः अवश्यं व्याप्तिज्ञानस्य अपेक्षा वर्तते। तर्हि अत्र प्रश्नं करोति। तर्हि व्याप्तिज्ञाने किं प्रमाणम् इति? प्रत्यक्षप्रमाणं वा, अनुमानप्रमाणं वा, शब्दप्रमाणं वा? तत्तु प्रत्यक्षप्रमाणम् इति वदामः। नाम महानसादौ वयं पश्यामः, तत्र धूमः वर्तते, अधः अग्निः अपि वर्तते। पुनः यज्ञशालायामपि वयं पश्यामः, धूमः वर्तते, अग्निः, अधः अग्निः अपि वर्तते। अतः धूमाग्न्योः सम्बन्धः बाह्यप्रत्यक्षेणैव ज्ञायते खलु इति चेत् नास्ति। नाम व्याप्तिः नाम सार्वकालिकं भवेत्। परन्तु प्रत्यक्षं किं करोति? वर्तमानकालिकधूमाग्न्योः सम्बन्धमेव स्वीकरोति, न तु सार्वकालिकम्। इत्युक्ते भूतभविष्यत्कालयोः ज्ञानं न स्वीकरोति। तस्मात् सार्वकालिकत्व अभावात् बाह्यप्रत्यक्षेण अस्माकं व्याप्तिज्ञानं नैव जायते। अस्तु, मानसिकप्रत्यक्षेण स्वीकुर्मः चेत् मानसिकप्रत्यक्षमपि
नैव जायते, मानसिकप्रत्यक्षेणापि नैव जायते, यतोहि बाह्यप्रत्यक्षस्य आश्रयत्वात् मानसिकप्रत्यक्षम्। अतः प्रत्यक्षप्रमाणेन अस्माकं व्याप्तिज्ञानं न जायते इति एकः विषयः। अस्तु, अनुमानेन स्वीकुर्मः। अनुमानप्रमाणेन इत्युक्ते धूमाग्न्योः व्याप्तिः अस्ति इति अनुमानप्रमाणेन वयं तदङ्गीकुर्मः इति चेत् तर्हि अनुमाने अपि व्याप्तिः वर्तते, तत्रापि व्याप्तिज्ञानम् अपेक्षते, तदर्थम् अनुमानान्तरम् अपेक्षते। एवं रूपेण तत्र अनवस्था भवत्येव, यदा कदापि अस्माकं व्याप्तिज्ञानं नैव जायते। अनवस्था विद्यमान, अनवस्था इति कश्चन दोषः, अतः अनवस्था विद्यमानत्वात् अवश्यम् अनुमानेन व्याप्तिज्ञानं जायते इति वक्तुं न शक्यते। अस्तु, अनुमानेन मास्तु, परन्तु शब्दः वर्तते। यः कोऽपि आगत्य धूमाग्न्योः व्याप्तिः वर्तते इति कथयति, तेन व्याप्तिः अस्ति इति प्रमाणीकृतत्वेन तेन अनुमितिः जायते इति चेत् तदपि वक्तुं न शक्नुमः। यतोहि तत्र शब्दस्य तु अनुमाने, शब्दः अनुमानेव अन्तर्भवति इति वैशेषिकः अङ्गीकरोति। अतः तत्र अनुमाने अन्तर्भावात् तस्य प्रामाण्यं निराकृतम्। तथापि गौतमप्रकारेण, नैयायिकप्रकारेण शब्दस्य पृथक् प्रामाण्यम् अङ्गीकृतं, तथापि अनवस्था भवति। कथमित्युक्ते एकस्य पदस्य एकस्मिन् पदार्थे शक्तिः, एकस्मिन् कथने सामर्थ्यं भवति, सा एव शक्तिः इति नाम्ना उच्यते। तर्हि कस्य पदस्य कुत्र शक्तिः अस्ति इति कथं ज्ञायते इत्युक्ते तदर्थं कानिचन साधनानि विद्यन्ते। तानि च शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यात् व्यवहारतश्च वाक्यस्य शेषात् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति। नाम अत्र अस्माकं शक्तिज्ञानं तु व्याकरणेन उपमान कोश आप्तवाक्यात् व्यवहारतः वाक्यस्य शेषः विवृतिः, एतैः साधनैः अस्माकं शक्तिज्ञानं जायते इति सर्वैः विद्वद्भिः अङ्गीकृतः विषयः। अत्र व्यवहारः, व्यवहारो नाम वृद्धव्यवहारः इत्युक्ते अत्र त्रयः पुरुषाः भवन्ति। कश्चन प्रयोजकवृद्धः, कश्चन प्रयोज्यवृद्धः, अन्यः व्युत्पत्तिर्बालः इति। नाम प्रयोजकवृद्धः किं करोति? गाम् आनय इति वदति। प्रयोज्यवृद्धः किं करोति? गाम् आनय। अनन्तरं गां नय इति कथनेन गां नयति। तदा व्युत्पत्तिर्बालः किं करोति? गाम् इति शब्दस्य गवि शक्तिः, आनयन इति शब्दस्य आनयनरूपक्रियायां शक्तिः, नयन शब्दस्य नयनरूपक्रियायां शक्तिः इति जानाति। एवञ्च अत्रापि वृद्धव्यवहाररूपलिङ्गेनैव शक्तिज्ञानं जायते। एवञ्च अत्रापि अनुमानस्य अपेक्षा भवत्येव, अनुमानस्य अपेक्षा विद्यमानत्वात् पुनः अनवस्था भवत्येव। अतः अस्माकं व्याप्तिज्ञानस्य विषये प्रत्यक्षं प्रमाणं न भवति, अनुमानप्रमाणं न भवति, शब्दः अपि प्रमाणं न भवति इत्यतः व्याप्तिज्ञानं कदापि न जायते। व्याप्तिज्ञानं विना परामर्शज्ञानं न जायते, अनुमितिः कदापि न जायते। अतः अनुमानस्य प्रामाण्यं नास्ति, केवलं प्रत्यक्षस्यैव प्रामाण्यं विद्यते। अस्तु, अनन्तरम् उपमानमपि अनुमानेव अन्तर्भवति इति सर्वैः अङ्गीकृतः इत्यतः उपमानस्यापि अधिकत्वेन प्रामाण्यं नास्ति। अनन्तरं शब्दविषये तावत् लोके विविधरूपशब्दाः दृश्यन्ते। एकः लौकिकशब्दः, अन्यः अलौकिकशब्दः। लौकिकशब्दः इत्युक्ते कश्चन आप्तः यदि वदति नदीतीरे पञ्चफलानि सन्ति इति यदि वदति, तदा सः गत्वा नदीतीरे गत्वा पञ्चफलानि स्वीकृत्य आगच्छति, सः प्रमाणमिति सः वदति। परन्तु यः वक्ता वर्तते सः लोकविडम्बनया वक्तुं शक्यते, उत वञ्चनां कर्तुं वा सः वक्तुं शक्नोति। अतः तस्मिन् वचसि प्रामाण्यं नास्ति एव। येन केनापि धनं स्वीकृत्य अधुना अस्मिन् लोके तत् दृश्यते एव, येन केनापि धनं स्वीकृत्य असत्यं सः वक्तुं शक्नोति, तेनैव अस्माकं सर्वं जड्ज्मेण्ट् अपि भवति। अतः तद् प्रमाणं न भवति। अस्तु, लोकशब्दं मा स्वीकुर्मः, परन्तु
अलौकिकशब्दः इत्युक्ते वेदः। तत्र प्रामाण्यम् अस्त्येव खलु इति चेत् वेदे बहुविधप्रमाणैः सह अप्रामाण्यं दर्शयति। तत्र उदाहरणत्वेन तत्र अनृतत्वं विद्यते इति कथयति। कथम् इत्युक्ते यथा उन्मत्तवाक्यं नाम पिच्चोड्, उन्मत्तः इत्युक्ते पिच्चोड्, तस्य वाक्ये तं वाक्यं वयम् अङ्गीकुर्मः वा? तस्य वाक्यं नास्ति। तथैव लोके अपि वेदे अपि पुत्रकामो पुत्रेष्ट्या यजेत इति यत्किञ्चित् वाक्यं वर्तते। अहं पुत्रकामेष्टि करणेनापि मया करणेनापि पुत्रः नोत्पद्यते, तर्हि तद् अनृतमेव उक्तं किल। पुनश्च मृदब्रवीत् आपः अब्रुवन् स्वधिते मैनं हिंसीः शृणोत ग्रावाणः इत्यादि अचेतनपदार्थानामपि तत्र सम्भाषणम् उक्तं। परन्तु लोके एवं दृश्यते वा? कुत्रापि मृत् भाषणं करोति वा? पाषाणः शृण्वन्ति वा? अतः एतत् सर्वमपि अनृतत्वस्य कथनात् तत् अप्रामाण्यं। पुनः स्वव्याहतमपि वर्तते। कुत्र इत्युक्ते उदिते होतव्यम् इति कथयति, अनन्तरं स एव वेदः अनुदिते होतव्यम् इति वदति। पुनश्च एक एव रुद्रः न द्वितीयः इति वदति। तथैव सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् इति कथयति। इति एतत् वाक्यं कथमस्ति इत्युक्ते मम माता बन्ध्या इति कथनं यथा स्वव्याहतं वर्तते, तथैव इदं वाक्यमपि स्वव्याहतम्। अतः वेदः अप्रमाणः। पुनश्च पुनरुक्तिः अपि वर्तते। पुरुषसूक्तं तावत् चतुर्षु वेदेषु विद्यते। कुतः? एकवारमेव वक्तव्यमासीत्। चतुर्षु वेदेषु अपि पुरुषसूक्तं विद्यमानत्वात् पौनरुक्तित्वात् तत्रापि अप्रामाण्यं। पुनः नैरर्थक्यमपि विद्यते। तृण्येव जर्भरि दुर्भरि इत्यादि बहूनि वाक्यानि विद्यन्ते। अतः निरर्थकवचनसत्त्वात् तदपि अप्रमाणं भवति। पुनः अप्रामाण्ये अपि अन्यदपि कारणं वर्तते। प्रमाणान्तरेण सिद्धः यः विषयः वर्तते तं विषयं यदा बोधयति तदापि अप्रमाणं भवति। उदाहरणार्थम् अस्माकम् अग्निर्हिमस्य भेषजम् इति वेदः कथयति। परन्तु अग्निः यदा शैत्यकालः भवति तदा वयं कुम्पटी इति कथयामः। तत्र यदि उपविशामः तदा अस्माकं शैत्यं निर्गच्छति। तद् वयं प्रत्यक्षेण अनुभवं प्राप्नुमः। तथापि वेदः वदति अग्निर्हिमस्य भेषजम् इति। परन्तु एतत् प्रमाणान् प्रत्यक्षेण सिद्धं विषयं सः पुनः बोधयति इत्यतः तद् अप्रमाणं भवति। एवं विरुद्धार्थप्रतिपादकत्वमपि विद्यते। एकमेवाद्वितीयं ब्रह्म इति प्रतिपाद्य पुनः ऋतं पिबन्तो सुकृतस्य लोके इति वदति। नाम एक एव आत्मा वर्तते इति वदति। एकः एव आत्मा, पुनः द्वौ आत्मनो स्तः इति। अतः विरुद्धार्थप्रतिपादकत्वात् तस्य अप्रामाण्यं भवत्येव। अतः प्रत्यक्षं विना अनुमानस्य प्रामाण्यं नास्ति, उपमानस्य प्रामाण्यं नास्ति, शब्दस्य प्रामाण्यं नास्ति इति सः सिद्धान्तं कथयति। च तदेव तमेव विषयं सः श्लोकरूपेण कथयति। न स्वर्गो नापवर्गो वा नैवात्मा पारलौकिकः नैव वर्णाश्रमादीनां क्रियाश्च फलदायिकाः। न स्वर्गः अपि नास्ति, अपवर्गः अपि नास्ति, आत्मा अपि नास्ति, परलोक एव नास्ति। अतः वर्णाश्रमैः याः विहिताः क्रियाः वर्तन्ते तेषाम् आचरणेन कदापि फलं नोत्पद्यते इति एकः विषयः। पुनः अग्निहोत्रं त्रयो वेदाः त्रिदण्डं भस्मगुण्ठनं बुद्धिपौरुषहीनानां जीविका भातृनिर्मिता इति कथयति। तस्य अभिप्रायः कः इत्युक्ते वेदे अग्निहोत्रादिकं प्रतिपाद्यते तत्सर्वमपि। पुनः त्रयः वेदाः, पुनः त्रिदण्डम् इत्युक्ते सन्न्यासिभिः यद् ध्रियते तत् दण्डं, पुनः भस्मलेपनम्, एतत् सर्वमपि बुद्धिहीन मानवानां कृते जीवनाधारत्वेन ब्रह्मणा निर्मितम् इति सः कथयति। पुनः सः एवम् आक्षिपति, पशुश्चेत् निहतस्वर्गं ज्योतिष्टोमे गमिष्यति स्वपिता यजमानेन तत्र कस्मान् न हिंस्यते। नाम यदि ज्योतिष्टोमयागे स्वर्गस्य हननेन यदि स्वर्गं प्राप्नोति तर्हि स्वपितुः एव हननं कुर्यात्, तेनापि स्वर्गं प्राप्नुयात् इति सः प्रतिपादयति। अनन्तरं मृतानामपि जन्तूनां श्राद्धं चेत् तृप्तिकारणं
निर्वाणस्य प्रदीपस्य स्नेहः संवर्धयेत् शिखाम् इति। नाम यदि मृतानां मनुष्याणां कृते श्राद्धकरणेन यदि तृप्तिः जायते इति चेत् शान्तस्य दीपस्यापि चमरु इति कथयन्ति तेलुगुभाषायां, तेनापि पुनः दीपस्य अभिवृद्धिः जायत। यथा न भवति तथैव श्राद्धकरणेनापि मनुष्याणां तृप्तिः न जायते। त्रयो वेदस्य कर्तारः भण्डधूर्तनिशाचराः चर्भरीदुर्बरी इत्यादि पण्डितानां वचस्सन्तं। नाम ये वेदान् अङ्गीकुर्वन्ति ते सर्वेपि भण्डधूर्तनिशाचराः इति वदन्ति। पुनः अश्वस्यात्र हि शिष्टं तु पत्न्याग्राह्यं प्रकर्तितं भण्डैः तद्वत् परं चैव ग्राह्यजातं प्रकीर्तितं मांसानां खादनं तद्वत् निशाचरसमीरितं। नाम अश्वमेधयागे पत्न्या अश्वस्य शिष्टं स्वीकर्तव्यमिति एतादृशविषयाः बहवः अशुद्धाः विषयाः तत्र वेदे प्रतिपादिताः। पुनः मांसभक्षणमपि तत्र प्रतिपादितम्। एतत् सर्वमपि राक्षससमं भवति। अतः एतत् सर्वं नाङ्गीकर्तव्यं। यावत्पर्यन्तं वयं जीवेम तावत्पर्यन्तं सुखेन जीवितव्यम्। ये लौकिकः मार्गः भवति स एव अनुसर्तव्यः, अलौकिकमार्गं कदापि न अनुसर्तव्यम् इति प्रधानः तेषां सिद्धान्तः वर्तते। आहत्य बृहस्पतिप्रणीतानि यानि सूत्राणि वर्तन्ते तानि मया सङ्कलितानि वर्तन्ते, तानि एकवारम् अहं पठामि। अथातः तत्त्वं व्याख्यास्यामः। तत्र पृथिव्यप्तेजो वायुरिति तत्त्वं केवलं 4 एव तत्त्वानि वर्तन्ते। पृथिवी अपो तेजः वायुः इति। तत्समुदाये शरीरेन्द्रियविषयसंज्ञा तेनैव ते एव शरीररूपेण परिणमिताः भवन्ति। तेभ्यः एव चैतन्यम् उपजायते। तदर्थं दृष्टान्तेन उक्तं किन्पादिभ्यः मदशक्तिवत् विज्ञानम् इति एकं सूत्रम्। अनन्तरं भूतान्येव चेतयन्ते, नाम शरीरमेव देह एव आत्मा इति। अनन्तरं चैतन्यविशिष्टकायः पुरुषः इति। अनन्तरं तस्य जीवनं कथं भवति इत्युक्ते जलबुद्बुद्वत् जीवः इति। यथा नीटिबुडुग यथा भवति तद्वत् मनुष्यस्य जीवनं भवति इति कथ्यते। अनन्तरं परलोकिनः अभावात् परलोकाभावः। परलोकिनः एव न सन्ति, ततः परलोकमपि नास्ति। मरणमेव अपवर्गः। मोक्षो नाम किम् अस्माकं मते, चार्वाकमते इत्युक्ते मरणमेव मुक्तिः इति कथयति। अनन्तरं धूर्तप्रलापस्त्रयी स्वर्गोत्पादकत्वेन विशेषाभावः। स्वर्गं जनयन्ति वेदाः इति विषये किमपि प्रमाणं नास्ति, इतः पूर्वं प्रतिपादितं। पुनः अर्थकामौ पुरुषार्थौ, केवलं तस्य मते केवल अर्थः न कामः, एतौ द्वौ एव पुरुषार्थौ। दण्डनीतिरी एव विद्या। पुनः प्रत्यक्षम् एकमेव प्रमाणं, लौकिकमार्गः अनुसर्तव्यः। एतानि बृहस्पतिना प्रणीतानि एतानि सूत्राणि इति आहत्य एतेषां सिद्धान्तः, एतेषां तत्त्वं तावत् एकं वर्तते। एतादृश अवकाशं कल्पितवद्भ्यः गुरुभ्यः नीलकण्ठमहाभागेभ्यः अहं पुनरेकवारं कार्तज्ञं निवेदयामि। उत्तमं भरद्वाज, शुभाशिषः बहु सम्यक् वर्तते। तत्र शास्त्रप्रमाणं दृश्यते, शास्त्रत्वं दृश्यते। एवञ्च शास्त्रम् अधीत्य यः ब्रुवति, यः प्रतिपादयति, तस्य व्याख्यानं पृथक् एव भवति इति भवान् अद्य निरूपितवान्। बहु सम्यक् वर्तते। शुभाशिषः शुभाभिनन्दनानि। यदि यः कोऽपि यत्किमपि ज्ञातुं, यद्यपि अयं नास्तिकदर्शनानि, अस्माकं भरद्वाजः नास्तिकदर्शनानि यद्यपि नाङ्गीकरोति, तथापि चार्वाकमतम् एवम् अत्र प्रमाणरूपेण प्रतिष्ठापितवान् तं समर्थितवान्, चार्वाकमतं समर्थितवान्। बहु सम्यक् वर्तते तस्य प्रतिपादनं, व्याख्यानं च। यदि यकोपि या कापि మీరెవరైనా ఏమైనా తెలుసుకోవాలనుకుంటే మా ఆచార్య అహం ప్రశ్నమిచ్చామి. పృచ్చతు నాన్న.